श्री गुरुचरणारविन्दाभ्यो नमः। सर्वेभ्यः सुखादि उपलब्धि साधनं निमित्तं मानः इति तर्कसङ्ग्रहे अस्माभिः पठितव्यं। मनसः लक्षणम् एवं उक्तं तर्कसङ्ग्रहं मौल्यम् अन्नं भट्टेः। दीपिकायां किमर्थं तदपेक्ष्य तर्कसङ्ग्रहे किमुक्तं तदपेक्ष्य किञ्चित् लघुभूतं लक्षणम् अत्र उच्यते। स्पर्शरहितत्वे सति क्रियावत्वं मनसः लक्षणं। स्पर्शरहितत्वे सति क्रियावत्वं यदि क्रियावत्वं मनसः लक्षणम् इत्येव वदामः किं भवति? पृथिवी अतिचितिष्ठेषु पृथिवी अतो तेजो वायु तेषु अतिप्रसक्तिः। अतः तत्र स्पर्शरहितत्वं तत्र स्पर्शरहितत्वं नास्ति। यतः पृथिव्यां जले तेजसि वायौ सर्वत्र स्पर्शवत्वमेव अस्ति, स्पर्शरहितत्वं नास्ति। तत्र एवं विधम् अतिव्याप्तिः वारितार्थम्। यदि केवलं स्पर्शरहितत्वं मनसः लक्षणम् इति वदामः तदा आकाशवीक्ष आकाश काल दिक् आत्मा तेषु अतिव्याप्तिः भवति। अतः तेषु स्पर्शरहितत्वं वर्तते। अत एव क्रियावत्वमपि इति। तेषु ते सर्वे विभुपदार्थाः। विभुपदार्थेषु क्रिया न सम्भवति इति कारणात् तत्र क्रियावत्वं नास्ति। आकाशादिषु क्रियावत्वं नास्ति। अतः तत्रापि अतिव्याप्तिः वर्तते। अतः स्पर्शरहितत्वे सति क्रियावत्वम् इति लक्षणं मनसः स्वीकर्तुं शक्नुमः। तच्च प्रत्यात्मनियतत्वात् इत्यपि उक्तं। तर्कसङ्ग्रहे उक्तं प्रत्यात्मनियतत्वात्। वेदान्ते तु आत्मा एव इति वदन्ति, किन्तु अस्माकं नैयायिकशास्त्रे तु आत्मानः अनेकाः, आत्मानः प्रत्यात् अनेकाः। अतः प्रत्येक आत्मनः एकः मनः आवश्यकं सुखभोगादि उपलब्ध्यर्थं। प्रत्येकम् आत्मा अनेकाः, आत्मानः अनेकाः। अतः मनांसि अपि अनेकान्येव अनन्तान्येव भवन्ति। अतः जीवात्मानः अनन्ताः, अतः मनांसि अपि अनन्ताः एव भवन्ति, अनन्तान्येव भवन्ति। अत्र मनसः परमाणुत्वरूपम् उच्यते, न तु मध्यमपरिमाणत्वं या परममहत्परिमाणत्वं। यतः मध्यमपरिमाणत्वे उच्यते अनित्यप्रसङ्गात् यन्मध्यमपरिमाणं तदनित्यं व्याप्यः इति नियमेन तत्र मध्यमपरिमाणे अनित्यत्वं सिद्ध्यति, नित्यः न भवति। अतः तत्र मध्यमपरिमाणत्वं न स्वीक्रियते। आत्ममनसः संयोगेन अनुभवः जन्यते इति अस्माभिः दृष्टव्यम्। आत्ममनस्संयोगस्य मनसः असमवायिकारणत्वात् ज्ञान अनुत्पत्तिः। यदि मनः असमवायिकारणम् इति वदामः संयोगे, मनसः आत्ममनस्संयोगे मनसः असमवायिकारणं तत्र ज्ञानस्य उत्पत्तिः न भवति। मनः यदि वयं वदामः मनः अपि विरुद्धपदार्थः, आत्मा अपि विरुद्धपदार्थः, विरुद्धे संयोगः भवति वा इति चेत् विरुद्धे तदपि संयोगः न अङ्गीक्रियते न भवति। आत्मा विभुः, मनः अपि विभुः। तदा द्वयोः विभुत्वात् सर्वत्र व्यापितत्वं वर्तते, व्यापितत्वं भवति। तदैव नित्यत्वमपि तेषां तयोः नित्यत्वमपि वर्तते। द्वयोः विभुपदार्थयोः संयोगे तत्र सर्वत्र व्यापितत्वमपि वर्तते, नित्यत्वमपि वर्तते चेत् तदा सुषुप्ति अवस्था न भवति। सर्वदा ज्ञानावस्था एव स्यात्। ज्ञानं सर्वदा वर्तते एव। यतः नित्यव्याप्यत्वेन सर्वत्र व्यापितत्वात् नित्यत्वात् द्वयोः विभुपदार्थयोः आत्मनसः संयोगे किं भवति? सुषुप्ति अवस्था न शान्तिः। यदि वयं पश्यामः जाग्रतावस्थायां किं भवति? मनसः सह कर्मेन्द्रियाणां ज्ञानेन्द्रियाणां तत्र व्यापारः भवति। ज्ञानेन्द्रिय कर्मेन्द्रियाः
तत्र कार्यं कुर्वन्ति, तत्र जागृतावस्था। स्वप्नावस्थायां यदि पश्यामः चेत् मनसः एव कार्यं तत्र वर्तते, अन्यबाह्यविषयं कार्यं न कुर्वन्ति। सुषुप्त्यवस्थायां तु ज्ञानमेव नोत्पद्यते, यतः वयं वदामः खलु सुषुप्ति अनन्तरं यदा उत्थानसमये वदामः सुखम् अवाप्स्यं न किञ्चित् अवेदिष्यम् इति वदामि। किम् आसीत् किम् अभूत् किञ्चिदपि वयं न जानीमः तत्समये सुषुप्तिसमये। अतः ज्ञानस्य ज्ञानं तत्र न वर्तते। यदि द्वयोः मनसः विभुत्व स्वीकार्य किं भवति, द्वयोः संयोगे सुषुप्ति अवस्था एव नश्यति। अतः मनसनैयायिकैः मनसः विभुत्वं न अङ्गीक्रियते, तथैव मध्यमपरिमाणं वा परममहत्परिमाणं वा न अङ्गीक्रियते, अणुपरिमाणत्वमेव मनसः अङ्गीक्रियते। तदेव तस्य विभुत्वम् इति न। धन्यवादाः। नमस्कारः।